श्रीकृष्णमन्त्रकवसं सौनका उवासः काममन्त्रं बालकः प्रभाकुमारेण स धीमता दत्तं परं श्रीहरे च सा दत्तभवन वक्तुमर्हति। सौतिरुवाच कृष्णेन दत्तो को लोके समूहाय ब्राह्मणे पुरा द्विमसात्यक्षरो मन्त्रो वेदेषु स सुदुर्लभः तं स ब्रह्म दत्तावु भक्त्य कुमाराय स तिमादे कुमारेण स दत्त च सा मन्त्र च सा वे द्विज। ओं श्रीं नमो भगवते रसमण्डले च वराय श्रीकृष्णाय स्वाहेदीं सं मन्त्रोऽस्य कल्पदायः महापुरुषोस्त्रं स गुरोक्तं कवसं स यत् अस्योपयोगिकं ध्यानं वेदोकदमेव स तेजोमण्डलरूपे स सूर्यकोटि समप्रभे योगी पिर्वञ्जितं धने योगः सिद्धगणे सुरैः दयानदे वैष्णवरूपं दपत्यन्दर सन्निधौ अतिवा कमनीया निर्वासनीयं मनोहरं नवनीलतलचयामं च रथभङ्गजलोसनं सारथा पर्वणचन्द्रस्य पङ्कबिम्बात्तिकादरं मुक्तपङ्क्तिविनिन्द एकतान्त पण्डितमनोहरं सांस्मितं मुरलिन्यस्तहस्तवलम्बनेन स कोटिकान्दपालववन्यलीलादमनोहरं चन्द्रलक्ष प्रभाजुष्टं पृष्टि श्रीयुक्तविक्रमं त्रिपाङ्गाङ्गमायुक्तं द्विभुजं पीठवाससं रत्नकेयूरवलयरत्र नुपुराभूषितं रत्नकुण्डलायुग्मेनाकाण्डस्थलाविराजितं मयूरविंशसुदं स रत्नमालाविभूषितं सोपीठमजनुपर्यन्तं मालदीव चन्दनोच्युत सर्वङ्गं भक्तानुग्रहकरं मणिगौस्तुप्रेद्रणवक्षः स्थलं समुज्ज्वलं वीक्षितं गोपिकापि च स च वङ्गिमलोसनायः रत्ययौवनयुक्तपिर्वेष्टि तभि सा सान्दातं भूषणैर्भूषितभि च सा राधवक्षः स्थलस्थितां ब्रह्मविष्णु शिववद्य सा पूजितां वन्दितं स्तुतं किशोरामराधिकान्तं चन्द्ररूपं परत्परं निर्लिप्तं साक्षिरूपं स निर्गुणं प्राकृतः परं दयेत् सर्वे च वरं तं स परमात्मनमीच वरम् इतं ते खादितं धनं स्तोत्रं स कवसं मुने मन्त्रोपयोगिकं सत्यं मन्त्र च स कल्पपादयः इति श्रीकृष्णमन्त्रकवसं सम्पूर्णम्।